पण असलं तरी चुकायला नको सामूहिकरित्या म्हणताना, यासाठी आपल्या समोर हातामध्ये दिलेलं आहे. तेव्हा बाप्पाचा जागर करताना आणि अथर्व शीर्षक पठण या ठिकाणी आलेल्या सर्व शाळांचं आणि शिक्षकांचे मनापासून आभार. काही क्षणात अजून शाळा येतात असलेल्या पाहुण्यांना नम्र विनंती आहे की आपण पठणास प्रारंभ करणार आहोत. जावळे सर, आपणास विनंती आहे की हॅलो, मुलींना विनंती आहे, या उजव्या बाजूच्या मुली जिथे कॅमेरा दिसतोय आपल्या हातातलं पॅम्पलेट त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्द्रसदम् तम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नारसन्धानम् संहिता सन्धिः सहिषा गणेशविद्या गणकरुषिः निचरुद्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गन्तम् चतुर्हस्तम् पाशमङ्कुशधारिणम् कृतम् च वरदम् हस्ते बिभ्राणम् मूषकद्वदम् रक्तल्लम्बोदरम् शूर्पपर्णकम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैः सुपूजितम् भक्तम् सत्यम् लक्ष्मी अहत्वम् मा अवभक्त्वम् सच्चिदानन्दातियोऽसि त्वम् प्रत्यक्षम् ब्रह्मासि त्वम् ज्ञानमयो विज्ञानमयोऽसि त्रयातीतः त्वम् मूलाधारस्थितोऽसि नित्यम् त्वम् शक्तिक्रियात्मकः त्वाम् वर्णादम् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् कारेण रुद्धम् एतत्तमनुस्वरूपम् तकारः पूर्वरूपम् अकारणपतिरदेवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् दन्तम् चतुर्हस्तम् पाशमङ्कुशधारिणम् कृतम् च वरदम् हस्ते बिभ्राणम् मूषकद्वदम् रक्तल्लम्बोदरम् शूर्पकर्णकम् रक्तवासितम् रक्तगन्धानयुक्ताङ्गम् रक्तपुष्पैः सुपूजितम् नमो व्यासपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तलम्बोदराय एकदन्ताय अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवाञ्चानमवशिष्याम् अवपश्चात्तात् अवपुरस्तात्
यानंतर